श्रीमन्नारायणीयं दशकम् 22 अजामिल मोक्षः अजामिल मोक्षम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपतान् गृहाश्रमे गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा कृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः ददौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् भिया पुरामनाक्त्वत्स्मृतिवासना बलात् जुहाव नारायण नामकं सुतम् दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्र वैभवात् पुरोऽभिपेतुर्भवदीय पार्षदः चतुर्भुजाः पीतपटा मनोहराः अमुञ्च सम्भाष्य विकर्षतो भटान् विमुञ्चतेत्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशा इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयी इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेर् इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य गौगान् महिमास्य तादृशः यथाग्निरेदांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति ऋतैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।